दशमी श्रेण्याः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं रचनात्मकं लेखनम् इति विषयं पठामः। अस्य अभ्यासस्य तृतीये भागे वयं कथाः इति विषयं पठामः। अधुना कथां पठामः। लघुकथा। पुरा गुजरातप्रदेशे एकस्मिन् ग्रामे एकं गुरुकुलम् आसीत्। तत्र 200 छात्राः गुरुभ्यः अनेकान् विषयान् पठन्ति स्म। तेषां भोजनादिव्यवस्थाम् एका नगरस्थिता संस्था अकरोत्। एकदा संस्थाधिकारिणः छात्रेभ्यः एकं वैद्यं प्रेषितवन्तः। सः 3 मासान् तत्र अवसत्, किन्तु कोऽपि रुग्णः तस्य समीपे चिकित्सायै न आगच्छत्। वैद्यराजः प्रधानाचार्यम् अपृच्छत्, किम् अत्र कोऽपि रोगी न भवति? प्रधानाचार्यः विहस्य अवदत्, वैद्यराज, अस्य एकं रहस्यम् अस्ति। अत्र सर्वे तदा भोजनं कुर्वन्ति यदा ते तीव्रक्षुधाम् अनुभवन्ति। यदा तेषां भोजनेन तृप्तिः भवति, ततः पूर्वमेव ते भोजनं त्यजन्ति। एतदेव एतेषां स्वास्थ्यस्य रहस्यम्। भवान् जानाति एव यत् स्वस्थाः नराः औषधं न सेवन्ते। तद्वचनं श्रुत्वा वैद्यः हसित्वा अवदत्, अत्र मम उपयोगः न अस्ति। अहं गच्छामि। नमस्कारः। यत्र रोगः तत्र वैद्यः। इमां कथां पठित्वा अधोलिखितप्रश्नानाम् उत्तराणि लिखामः। प्रथमः प्रश्नः। कति संख्याकाः छात्राः गुरुकुले पठन्ति स्म? कति इति प्रश्नवाचकपदेन संख्यात्मकम् उत्तरं भवति। पश्यन्तु, अत्र वाक्यं वर्तते, तत्र 200 छात्राः गुरुभ्यः अनेकान् विषयान् पठन्ति स्म इति। अस्मिन् वाक्ये संख्यापदं किम्? अस्मिन् वाक्ये संख्यापदं 200 इति। अतः अस्य प्रश्नस्य उत्तरम् एकपदेन वर्तते 200 इति। द्वितीयः प्रश्नः। प्रधानाचार्यः विहस्य वैद्यं किमवदत्? पश्यन्तु कथायाम्, अत्र अस्य प्रश्नस्य उत्तरं वर्तते। प्रधानाचार्यः विहस्य वैद्यम् अवदत् यत् अत्र सर्वे तदा भोजनं कुर्वन्ति यदा ते तीव्रक्षुधाम् अनुभवन्ति। यदा तेषां भोजनेन तृप्तिः भवति, ततः पूर्वमेव ते भोजनं त्यजन्ति इति। अतः अस्य उत्तरं भवति, अत्र सर्वे तदा भोजनं कुर्वन्ति यदा ते तीव्रक्षुधाम् अनुभवन्ति। यदा तेषां भोजनेन तृप्तिः भवति, ततः पूर्वमेव ते भोजनं त्यजन्ति। तृतीयः प्रश्नः। रिक्तस्थानपूर्तिं कुर्मः। 3 मासान् तत्र अवसत्, किन्तु कोऽपि तस्य समीपे न आगच्छत्। कथायाम् एतत् वाक्यम् एवं वर्तते, किन्तु कोऽपि रुग्णः तस्य समीपे चिकित्सायै न आगच्छत् इति। अधुना वदन्तु, प्रथमे रिक्तस्थाने किं पदं पूरयामः? रुग्णः इति पदं रिक्तस्थाने पूरयामः। द्वितीये रिक्तस्थाने किं पदं पूरयामः? द्वितीये रिक्तस्थाने चिकित्सायै इति पूरयामः। चतुर्थः प्रश्नः। स्वस्थाः नराः औषधं
न सेवन्ते। अत्र स्थूलपदयोः किं विशेषणपदम्? विशेष्यस्य यत् पदं विशेषतां दर्शयति तत् विशेषणं भवति। नराः स्वस्थाः इत्यत्र स्वस्थता नराणां विशेषता वर्तते। अतः स्वस्थाः इति पदं विशेषणं वर्तते। पञ्चमः प्रश्नः। तैः एकः वैद्यः प्रेषितः इति रिक्तस्थाने किं वाक्यं प्रयुक्तम्? अधुना कथायाम् एतत् वाक्यं पश्यामः। कथायाम् एतत् वाक्यम् एवं प्रयुक्तम्। एकदा संस्थाधिकारिणः छात्रेभ्यः एकं वैद्यं प्रेषितवन्तः इति। अतः अस्य उत्तरमपि एतदेव वाक्यं भवति। एकदा संस्थाधिकारिणः छात्रेभ्यः एकं वैद्यं प्रेषितवन्तः। षष्ठः प्रश्नः। अत्र मम उपयोगः न अस्ति। अस्मिन् वाक्ये मम इति पदं कस्मै प्रयुक्तम्? मम इति सर्वनामपदं वर्तते। सर्वनामपदस्य प्रयोगः संज्ञापदस्य स्थाने भवति। अत्र मम उपयोगः न अस्ति इति वाक्यं वैद्यराजः वदति। अतः मम इति पदं वैद्यराजाय प्रयुक्तम्। सप्तमः प्रश्नः। वैद्यराजः प्रधानाचार्याम् अपृच्छत्। कथानुसारं किम् इदं वाक्यं शुद्धम् अशुद्धं वा? अस्मिन् प्रधानाचार्याम् इति पदं स्त्रीलिङ्गे वर्तते। कथायां वाक्यं पुल्लिङ्गे अस्ति। अतः एतत् वाक्यम् अशुद्धम्। यतोहि कथायां वाक्यं वर्तते वैद्यराजः प्रधानाचार्यम् अपृच्छत् इति। अष्टमः प्रश्नः। अस्याः कथायाः समुचितं शीर्षकं लिखामः। कथायाः केन्द्रबिन्दुः वर्तते स्वास्थ्यम्। अतः अस्याः कथायाः समुचितं शीर्षकं स्वास्थ्यस्य रहस्यम् इति सम्यक् भवति। मित्राणि, अधुना द्वितीयां कथां पठामः। लघुकथा। एकदा कश्चित् नरः आखेटाय अगच्छत्। सः सर्वं दिनं वने अभ्रमत्, किन्तु कमपि पशुं न अपश्यत्। सायङ्काले यदा स्वगृहं प्रति आगच्छति स्म, तदा सः एकां पुत्रसहितां हरिणीम् अपश्यत्। सः नरः अश्वेन तस्याः अनुसरणम् अकरोत्, किन्तु सा मृगी कुत्रचित् अदृश्या अभवत्। ततः सः तस्याः शावकं गृहीत्वा अश्वस्य पृष्ठे बद्धवान्। अश्वम् आरुह्य सः नरः किञ्चित् दूरं गत्वा अपश्यत् यत् पुत्रस्नेहव्याकुला सा मृगी अपि पुत्रम् अनुसरति स्म। सः अचिन्तयत्, एषा हरिणी स्वप्राणमोहं त्यक्त्वा पुत्रं रक्षितुम् इच्छति। अहो, एतां निराशां न करिष्यामि इति विचार्य सः मृगीशावकम् अमुञ्चत्। हरिणी प्रसन्ना अभवत्। तस्याः नयनयोः कृतज्ञताभावः आसीत्। एतद् विलोक्य सः परम् आनन्दं प्राप्तवान्। उपरि दत्तां लघुकथां पठित्वा अधोलिखितान् प्रश्नान् उत्तरामः। प्रथमः प्रश्नः। स्वशावकं प्राप्य हरिण्याः नयनयोः कः भावः आसीत्? कथायां वाक्यं वर्तते, तस्याः नयनयोः कृतज्ञताभावः आसीत् इति। अतः अस्य प्रश्नस्य एकपदेन उत्तरं वर्तते कृतज्ञताभावः इति। द्वितीयः प्रश्नः।
अश्वम् आरुह्य स नरः किञ्चित् दूरं गत्वा किं पश्यति? कथायाम् एतत् वाक्यम् एवं वर्तते। अश्वम् आरुह्य सः नरः किञ्चित् दूरं गत्वा अपश्यत् यत् पुत्रस्नेहव्याकुला सा मृगी अपि पुत्रम् अनुसरति इति। अतः अस्य प्रश्नस्य उत्तरम् पुत्रस्नेहव्याकुला सा मृगी अपि पुत्रम् अनुसरति। तृतीयः प्रश्नः। रिक्तस्थानपूर्तिं कुर्मः। सः अचिन्तयत् एषा हरिणी त्यक्त्वा पुत्रं रक्षितुम् इच्छति। अहो, एतां न करिष्यामि। कथायाम् एतत् वाक्यम् एवं वर्तते। सः अचिन्तयत् एषा हरिणी स्वप्राणमोहं त्यक्त्वा पुत्रं रक्षितुम् इच्छति। अहो, एतां निराशां न करिष्यामि इति। अतः अत्र प्रथमे रिक्तस्थाने स्वप्राणमोहम् इति पदं पूरयामः। द्वितीये रिक्तस्थाने च निराशाम् इति पदं पूरयामः। चतुर्थः प्रश्नः। सः सर्वं दिनं वने अभ्रमत्। अत्र स्थूलपदयोः किं विशेषणपदम्? अस्मिन् वाक्ये दिनम् इति पदं विशेष्यं वर्तते। विशेष्यस्य विशेषतां यत् पदं दर्शयति तत् विशेषणं भवति। अतः सर्वम् इति पदं दिनस्य विशेषतां दर्शयति। अतः सर्वम् इति पदं विशेषणं वर्तते। पञ्चमः प्रश्नः। सा कुत्रचित् अदृश्या अभवत्। सा इति पदं कस्मै प्रयुक्तम्? सा इति पदं हरिण्यै प्रयुक्तम् अस्ति। कथायां हरिण्याः प्रसङ्गः प्रचलति। सा इति पदं स्त्रीलिङ्गसर्वनामपदं वर्तते। सर्वनामपदं संज्ञापदस्य स्थाने प्रयुज्यते, यतोहि हरिणी इति पदं स्त्रीलिङ्गे वर्तते। षष्ठः प्रश्नः। वाक्यद्वयं योजयत। सः अश्वम् आरोहति, किञ्चित् दूरं च गच्छति। अत्र एकं वाक्यं भवति। सः अश्वम् आरुह्य किञ्चित् दूरं च गच्छति इति। आरुह्य इति पदे आ उपसर्गपूर्वकं रुः धातोः ल्यप्रत्ययः अस्ति। सप्तमः प्रश्नः। प्रातःकाले अस्य विलोमपदं लिखत। प्रातःकाले इत्यस्य विलोमपदं वर्तते सायङ्काले इति। अस्याः कथायाः समुचितं शीर्षकं लिखत। कथा पुत्रस्नेहव्याकुलायाः हरिण्याः वर्तते। अतः अस्याः कथायाः समुचितं शीर्षकं वर्तते पुत्रस्नेहः इति। एवम् अनेन सह रचनात्मकं लेखनम् इत्यस्य तृतीयः भागः अत्रैव समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।